हरि हरि बोल हरि हरि बोल नमः हरि ओम महाष्टपुरधं शाखा पुरा प्रवृद्धा विषया प्रवालः अनाष्टमूलानि कर्मानुबन्धीनि मनोस्य लोके नरोपमस्ते हतथोपलभ्यते तन्तो न चादीन च प्रतिष्ठा अസുवार्थमेन सुनिर्दात परिमागितात्यं यस्मिन्गतानानि वदन्ति भूयः पुरुषं प्रपद्ये जपः प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामः दत्तेर्विमुक्तात्मनीश्वरः भेद्वैतानि सञ्जातिर्वायुगन्धानि वासयात् श्रोत्रं चक्षुस्पर्शनं च तेजमित्यमामगं नामाविष्टिचौषधि सर्वा सोमवारसात्मकः अहन्तैस्वान्नो भूत्वा प्राणिनां देहवासः चित्ता अजमन्यं चतुर्विधं करमाश्च चाहं हृदि सन्निविष्टा मातः स्मृतिज्ञानमपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृतुवेदविदेवचाहं वावैवं पुरुषो लोके क्षरश्चाक्षर एव च क्षरस्तर्वाणि भूतानि कुतस्थोऽक्षर उच्यते उत्तमः पुरुषस्तन्या परमात्मेभ्रावतः यो लोकोत्रयमाविश्य विभक्त्यावय ईश्वरः तस्मात्क्षरमतीतोः अक्षरा कविचोत्मेवमसन्मूढो जानाति पुरुषोत्तम सर्वाणि जगति मां सर्वनाय वासुदेवाय देवकीनन्दनाय च नन्दगोपाय गोविन्दाय नमो नमः सच्चिदानन्दरूपाय विष्णुभ्यं नमामि नारायणाय नित्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि